वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्राधिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। कृतेन अनेन अद्यतने आचार्यवसिष्ठकृतं शिवदारिद्र्यदहन स्तोत्रपाठाख्येन कर्मणा कर्मणाधीश्वरो भवानी शङ्कर महारुद्र महामृत्युञ्जय श्री भगवत्केदारेश्वर चरणारविन्दं प्रीयतां नमः। श्री साष्टाङ्ग शिवार्पणमस्तु। शिवायै इदं नमः। श्री साष्टाङ्ग जगदम्बार्पणमस्तु। अम्बा प्रियतां नमः। हरः ॐ तत्सत्, हरः ॐ तत्सत्, हरः ॐ तत्सत्। बोलो केदारेश्वर महादेव की जय। सत्य सनातन वैदिक धर्म की जय। ॐ नमः पार्वती पतये। शिव हर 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 महादेव शंभो।